अथ षष्ठकाण्डे तृतीयप्रश्नः प्रारम्भः। ृष्णिजानुपवतया निर्वैयज्ञस्य चात्कालं यज्ञस्य दया नित्याय देवा वैयज्ञं पराजयन्ततमाग्नेत्रात् पुनरपाजयन्नेतत्रैयज्ञस्यापराजितं यदाग्नेत्रात्युष्णियान् विहरति यदेव यज्ञस्यापराजितं तत एवैनं पुनस्तनुते पराजित्येव खलु वा एते यन्ति ये बहिष्पवमानगो सर्पन्ति बहिष्पवमाने स्तुतःहरपरिसृणायि पुरोडाशाकु अलङ्कुर्विधि यज्ञमेवापजित्य पुनस्तन्नायन्द्रिङ्गारयत्वे समने विहरति शलाकाभिस्तृतीयगो सशक्तायाथो सम्भरत्येवैनधिष्णिया वा अमस्मिन् लोके सोममरक्षन्तेभ्योऽ सोममाहरन्तमन्ववायन्तं पर्यविशलये एवं वेदविन्दते परिवेष्टारन्ते सोमपीठे नव्यान्दते देवेषु सोमपीठमैच्छन्दतां देवा अब्रुवन्दे त्वे नामने गुरुत्वमथ प्रवाप्स्य धनवेत्यग्नयो वाकसदिष्टयास्तस्माद्दिनामाब्राह्मणो दृगस्तेषाङ्गेनेऽधिष्ठं पर्यविशन्ते सोमपीठं प्राप्नुवन्नावनीयाग्नेत्रियो होत्रियो माद्यालीयस्तस्मात्तेषु जुह्वत्यधिहाय सोमवीचेनार्जन्तदेवा वैयाः प्राचीराहते रजोर्ये पुरस्तादसुरा आसन्तागस्ताभिप्राणदन्दया प्रदेजेर्ये पश्चादसुरा आसन्तागस्ताभिरपानदन्दप्राचीरन्या आहुदयो होयन्ते प्रत्यङ्गाधीनादुष्णीयान्याघारयति पश्चाद्येव पुरस्ताच्चैजमानो प्रादुर्यान् प्रणदते तस्मात् पराजे प्रजा प्रवीयन्ते प्रदेजेत्यायन्ते प्राणा वा एते निर्दिष्टयाजर्थर्यप्रत्यङ्गिष्टयानधिसत्ते प्राणान् सङ्कर्षेत्प्रमायिकस्यान्नाभिर्वा एषा यज्ञस्य यद्धोतोऽर्थः खलु वीनाभ्ये प्राणो वाङ्गपानो यदर्थर्यप्रत्यङ्गोदारमधिसर्पेदपाने प्राणन्दध्यात्प्रमायिकस्यान्नाध्वर्युपगाये त्वाग्रीर्यो वाध्वर्य यदध्वर्युपगाये दत्तात्रे वा चकु संप्रयच्छेत् पशासुकास्य वाक्स्यात् ब्रह्मवादिनो वदन्ति नाशग्रस्थिते सोमे धर्यः प्रत्यं सदति या तथ गतादाक्षिणानि होतमेति या मोहि सदेशाङ्गस्माः देवायामं वायामं वानुज्ञास्यन्त्येत्युत्तरेणाग्नीत्रं परीत्यजहोतदाक्षिणानि न प्राणान् सङ्कर्षजन्यन्ये दृष्ट्या उप्यन्तेनान्येयान्निवपतितेन तान् प्रीणाति यान्न निवपतीतनुदिशतितेन स्वर्गाय वा एतानि लोकाय होयन्ते यद्वै सज्जनानि त्वाभ्याङ्गारभवत्येजहोदत्यपाद्यजमानः प्रतिष्ठित्या आग्नेयेन्द्रेजहोत्यन्तरिक्ष एवाक्रमद आहवनीयेजहोति स्वर्गमेवैनं लोकं गमयति देवानुवै स्वर्गं लोकं यतो रक्षाकस्य जिघागो सन्ते सोमेन राज्ञा रक्षाकस्य महत्याप्तमात्मानं कृत्वा स्वर्गं लोकमायन्नक्षसामलाभायात्तस्वामा भवत्यथ वै सज्जनानि जहोदरक्षसामहत्यै त्वं सोमतु नो कृत्यैत्याहतु नो कृत्ये सत्येषाभ्योऽन्यकृतेभ्यैत्याहान्यकृतानि रक्षाकस्युरुयन्दासिवृणस्मृति दिवा वै ददाहजुषाणोक्तराज्यस्य वेत्त्याहाप्तमेवैरमानं कृत्वा स्वर्गं लोकं गमैरक्षसामनुपलाभाया सोमं ददत आक्रावण आवायव्यान्याद्वाणकस्मत्पत्तिमानयन्तन्वरागं प्रवर्तयन्धिरावदेवास्यास्तिरेण सह स्वर्गल्लोकमेतमेवर्गस्य लोकस्याभिनीत्यैत्रावण्णो वायव्यानित्राणकलशमाग्नीर्गृह्णते यत्सहोपवासयेदपवायेद सौम्यच्चा प्रपादयदस्वैवैनं देवतया प्रपादयत्यदित्यास्वदोऽस्वदित्यास्वदासीदेत्याह यथा यजरेवैतत्यजमानो वा एतस्य परागोप्ता
भवत्येषो देवसविदः सोमैत्याः सवितृप्रसोद एवैनम् देवताभ्यः सम्प्रयच्छत्वे तत्त्वगुं सोम देवो देवानुपागा इत्याह देवो ह्येषम् देवानुपैतीदमहम् मनुष्यो मनुष्यानित्याह मनुष्यो ्यान्न प्रोजात प्रजापशुर्यजमानस्यात् सह प्रजया सह राजस्पोषेणेत्याह पशुभिः सहेमम् लोकमुपावर्तते नमो देवेभ्य इत्याह नमस्कारो हि देवानागस्वधा पितृभ्य इत्याहस्वधाकारो हि पितृणामिदमहन्निर्वर्णस्य पाशादित्याह वर्णपाशा देव निर्मुच्यते मृतपद आत्मनः पूर्वातनो राधेयेत्याहत्मेदैत्यसीयांश्रेवसे भूते वैष्णव्यत्याहुत्तायोपमुच्छैत वैष्णवो वै देवतयायोपस्व एवैनम् देवतयाच्छैत्यज्ञानगान्नान्यानुपागामित्याह दिह्यन्याने दिनान्यानुपैत्यर्वाक्पावरैरविदम् परोवरेत्याहार्वाज्ञानम्बरेर्विन्दति परोवरे स्तम्बादिशय वैष्णवम् देवयज्ञाया इत्याह देवयज्ञायैह्येनम् जुषदे देवस्त्वा सवितामत्वा नक्त्याह तेजसैवैनमनक्षोषधेत्रायस्वैनक्षस्वदितेमैनगुंहिगुं ोकायोगात्रयतोभिभ्यदिवग्रेण मालेखेरन्तरिक्षम् मध्येनमायुगुंसेनित्याहैपेवैनलोकेभ्यश्वमेति वनस्पते शतवलिशोभ्योहेत्यावृष्टिनेदोतस्मादावृष्टिनाद्वृक्षाणाम् भूयागुंसवत्तिष्ठन्ति सहस्रवलिशाभिवयगुरुहे ृश्चेदधैषञ्जमानस्य प्रमायकृतस्यात्यङ्गामयेता प्रतिष्ठितस्यादित्यारोहम् तस्मै वृश्चेदेशवैव वनस्पती नाम प्रतिष्ठितो प्रतिष्ठित एव भवतीयङ्गामयेता पशुस्यादित्यवर्णम् तस्मै शुष्काग्रम् वृश्चेदेशवैव वनस्पती नाम पशव्यो पशुरेव भवतीयङ्गामयेत पशुमान् स्यादिति बहुवर्णम् तस्मै बहुशाखम् वृश्चेदेशवैव वनस्पती नाम ङ्गामयेतोपैनमुत्तरो यज्ञो न मेदिति पञ्चाक्षरा पङ्क्तिपान्तो यज्ञ उपैनमुत्तरो यज्ञो नमतिषणरत्नम् प्रतिष्ठाकामस्य षड्वारतवृतिष्वेव प्रतिष्ठति सप्तारत्नम् पशुकामस्य सप्तपदाशक्वरे पशवश्यक्वरे पशूनेव वरुन्धेर्वारत्नम् तेजस्कामस्य त्रिवृता स्तोमेन संविदम् तेजस्तेजस्येव भवत्येकादशारत्यमिन्द्रियकामस्यैकादशाक्षरात्युष्टिन्द्रियन्द्रियाव्येव भवति पञ्चदशारत्यम् भ्रातृयोगलः पञ्चदशो सप्तदशारत्यम् प्रजाकामस्य सप्तदश प्रजापतिः प्रजापतेराप्याकविभूषत्यरत्नम् प्रतिष्ठाकामस्यैकविभूषस्तोमानाम् प्रतिष्ठा प्रतिष्ठत्याष्टाश्रिर्भवत्यष्टाक्षरा गायत्री तेजो गायत्री गायत्री यज्ञमुखम् तेजसैव गायत्र्या यज्ञमुखेन संवितः पृथिव्यै त्वान्तरिक्षाय त्वाधिवेत्याहैभ्य एवैनम् लोकेभ्यः प्रोक्षति पराञ्चम् प्रोक्षति पराणि महिसुवर्गो लोकः क्रोहमिव एतत्करोति यत्खनत्यपोवनयति शान्त्यैरवतीरवनयत्योर्वैयोदितमानेन योपसंयुतो यावानेव यजमानस्तावतीमेवास्मिन्नोर्जम् दधाति तृणागुंसकनमसीति बलिहिरमस्तिनादिमित्रदेवत्याहेतद्यन्निखातम् यत् बलिहिरणमस्तेतिमनिघात् स्यामेवैनम् विनोदयोपशकर्मवास्येदसमेवैनम् विनोदेवस्वास पितामध्वानकृतैवैनमलकृतिपराभ्यस्वौषधीभ्य इति जशालम् प्रतिमुञ्चति तस्माच्छीर्षत औषधयः परम् जनकृते जोपाराज्यञ्जमानेनाग्निष्ठाश्रिस्तम्भिताश्रमलक्रियजमानमेव तेजसान्तमलक्रान्तमेव यजमानम् तेजसानक्ति सर्वतः परिमृषत्यपरिवर्गमेव स्मिन् तेजो तथास्तभानान्तरिक्षम् प्रणेत्याहैषान् लोकानाम् विधत्ये वैष्णव्यत्याकल्पयति वै
वैष्णवो वै देवतया यो वस्वैवैनम् देवतया कल्पयेदत्वाभ्याम् कल्पयेदित्युपाद्यजमानः प्रतिष्ठित्ययम् कामयेतदेतसैनम् देवताभिरिन्द्रियेणमित्यक्लिष्ठान्तस्याश्रिमाहवनीयादत्थम् वेत्थम् वादिनापयेत्तेजसैवैनम् देवताभिरिन् ्यर्थयदियम् कामयेतदेजसैनम् देवताभिरिन्द्रियेण समर्थयेयमित्यक्लिष्ठान्तस्याश्रिमाहवनीयादसंविनयाद्यैवैनम् देवताभिरिन्द्रियेण समर्थयति ब्रह्मवनिन्द्राक्षत्रपरिमित्याहयथायजुरेवैतत्परिव्ययत्योर्मैदशनायजमानेन योपस्संहितायमानमेवोर्जासमर्थयतिनाभिदघ्ने परिव्ययति नाभिदघ्न एवास्मागोर्जन्दधातिस्मान्नाभिदघ्न ऊर्जाभुञ्जतेयम् कामयेतोर्जैनम् यर्थयेयमित्योर्ध्वान् वादस्यावाचीम् वावोहेदोर्जेवैनम् यर्थयति कामयेत वर्षकः पर्जन्यस्यादित्यवाचीमवोहेदृष्टिमेव न यच्छति इति कामयेतावर्षकस्यादित्योर्ध्वामनोहे दृष्टिमेवोद्यच्छति पितृणान्यघातम् मनुष्याणामोर्ध्वन्यघातादारशनाया ओषधीनागुणरशना विश्वेषान्देवानामोर्ध्वगुणरशनाया दुषादादिन्दस्य दुषालगुं साध्यानामतिरिक्तगुं सवा एष सर्वदेवत्यो यद्योगो यद्योगम् विनोद सर्वा एव देवता वै देवास्वर्गम् लोकमायन्ते मन्यन्त मनुष्याणोन्वा भविष्यन्ति ध्येयोपेन योपयित्वा स्वर्गम् लोकमायन्तमुषयोपेनैवान प्राजानन्दद्योपस्ययोपत्वम् यद्योपम् विनोदसुवर्गस्य लोकस्य प्रज्ञाते पुरस्ताद्धियज्ञस्य प्रज्ञायते प्रज्ञातगुहितद्यतिपन्न आहृतम् कार्यमासीदि साध्या वै देवायज्ञमध्यमन्यन्ततानि यज्ञानास्पृशत्तानि यद्यज्ञस्यातिरिक्तमासीत् तदस्पृशतिरिक्तम् वा एतद्यज्ञस्य यदज्ञाभग्निम् हृत्वा प्रहृत्यतिरिक्तमेतद्योपस्य यदोत्थञ्जशाधात्तेषाम् दद्धागधेयम् तानेव तेन प्रेणादि देवा वै सद्यस्थिते सोमे प्रसृजो हरन् प्रयोपन्ते मन्यन्तेश संवा इदम् कर्म इति ते प्रस्तरग्रसृजान् निष्क्रयणमपश्यन् स्वरम् योपस्य सद्यस्थिते सोमे प्रप्रस्तरगुम् हरति जहोति स्वरमयज्ञमेषसाया स्वाभ्या वै देवा अस्मिन् लोकः सन्नान्यत्किञ्चनमिषत्तेऽग्निमेवाग्नये मेधाया लभन्त मह्यम् यदा लभ्यमविन्दम् ततो वा इमाः प्रजाः प्राजायन्त इदग्नाभग्निम् वसित्वा प्रहरति प्रजानाम् प्रजननाय रुद्रो वा एषैरग्निर्यजमानः पशुर्यत्पशुमालभ्याग्निम् मन्थे रुद्रायजमानमपि दध्याक्रमायुगस्यादसो खल्वा हरग्नः सर्वा देवता हविरेतद्यत्पशुरित यत्पशुमालभ्याग्निम् मन्थे ैवासन्नाय सर्वा देवता जनयत्रिपाकृत्यैव मन्थस्तन्नेवालत्थन्नेवानालब्धमग्नेत्याहाग्नेशेदजनित्रम्भृणोस्थैत्याह वृषणोत्येदा ब्रह्मस्यस्यायुरसीत्याह मिथुनत्वाय कृतेनाग्ने वृषणम् ददातामित्याह वृषणव्यषेते ददाते ये अग्निङ्गायत्रम् छन्दो न प्रजाय स्वेत्याह छन्दोभिरेवैनम् मृजनयत्यग्नये मच्छमानाया न पुरोहीत्याह सावित्रे मृषणम् वाह सवितृप्रचोद एवैनम् मन्थर जातायानुप्रोहि प्रह्रियमाणायानुप्रोहेत्याह काण्डे काण्ड एवैनम् क्रियमाणे समर्थयति गायत्रे सर्वान्वाह गायत्रिछन्दा वा अग्निस्येनैवैनम् छन्दसा समर्थेत्यज्ञपराभवत्यज्ञम् मधित्वा प्रहृदितो सम्भवन्तो यजमानमभिसम्भवतो भवदन्नस्समनसा मित्याह सान्ते प्रहृत्यजहोतजातायैवास्मान्नमपि दधात्येन जहोत्येतद्वा अग्ने प्रियम् धामयदाज्यन्द्रियेणैवैनम् धाम्ना समर्थयत्यथो ज्येत्वेति बहिरादत्त इच्छत इव ह्येषयो यजत उपवीरसीत्याहो बह्येनानाकरोत्युपो देवान् दैवीर्विषप्रागरित्याह दैवीर्येदाविशस्सदेवानुपयन्तिरन्येदृशैत्याहत्यजो वै वन्नयौसिजस्तस्मादेवमाह बृहस्पते धारयावसोमेत्याह ब्रह्म वै देवानां बृहस्पति ब्रह्मणैवास्मि पशोनवरन्धे हव्याते स्वतन्त्रामित्याह स्वदयत्येवैनां देवत्वष्टर्वसुरण्वेत्याहत्वष्टा वै पशूनां ोपकृद्रोपमेव पशुसन्नदादिरेव तेरमध्वमित्याह पशुभो वै रेवते पशुनैवास्मै रमयति देवस्य त्वासविदः प्रसवैदर्शनामादत्ते प्रसोत्याश्विनाद्बाहुभ्यामित्याहाश्विनो हि देवानामध्वर्यो आस्ताम् ओष्माहस्ताभ्यामित्याह इत्यार्थस्य त्वा देवः विप्राशेनारभ इत्याह सत्यम् वा अर्धगो सत्येनैवैनमतेनारभदेक्ष्मया प्रत्यञ्चम् प्रतिमम्
पञ्चम् दिव्यावृत्येतर्षामानुषानि दिनेनक्तिधृत्याभ्यस्तोषधेभ्यः प्राक्षामेत्याहाभ्याष्टेशपोषधेभ्यः सम्भवति यत्पशुरपाम् पेरुरसेत्याहैषह्यपाम् पातायो मेधायारभ्यते स्वात्म् यत्सदेवकम् हव्यमापो देवे स्मृततैनमित्याहसुतयेत्येवैनमुपरिष्ठाक्रोक्षभ्युपरिष्ठा देवैनम् मेध्यङ्करादिपायेत्यन्तरत एवैनम् मेध्यङ्करोत्यधस्तादिपोक्षति सर्वत एवैनम् मेध्यङ्करोति अग्निना वैहोत्रा देवा असुरानव्यभवन्नग्नये समिध्यमानायामब्रूहीत्याह भ्रातृया विभोक्ति सप्तदशसामिधेनीरन्वाह सप्तदश प्रजापतिः प्रजापतेराप्ति सप्तदशान्वाह द्वादशमासा पञ्चत्तवत्सरः संवत्सरम् प्रजाः न प्रजायन्ते प्रजानाम् प्रजननाय देवा वैसामिधेनीरनोच्च यज्ञम् नान्वपश्यन् स प्रजापतिस्तोष्णीमाघारमाघारयत्ततो वै देवायज्ञमन्वपश्यनयतोष्णीमाघारमाघारयति यज्ञस्यानुख्यात्या असुरेषु वै यज्ञ आसीत् तम् देवास्तोष्णीकम् होमेनावृन्दयत्तोष्णीमाघारमाघारयति भ्रातृयस्यैव तद्यज्ञम् वृङ्गे वर्धेन् सम्माष्टिपुनात्येवैनान्तस्त्रियावृद्धियज्ञोऽर्क्षतामुपहत्ये द्वादश सम्पद्यन्ते द्वादशमासाः संवत्सरः संवत्सरमेव प्रीणात्यथो संवत्सरमेवास्मा उपदधाति सुवर्गस्य लोकस्य समष्टीशिरो वा एतद्यज्ञस्य घारोऽग्निः सर्वा देवता यदा घारमाघारयति शीर्षत एव यज्ञस्यमानः सर्वा देवता अवरुन्धे शिरो वा एतद्यज्ञस्य यदा घार आत्मा पुषुराघारमाघार्य पुषणो समनक्यात्मन्नेव यज्ञस्य शिरः प्रतिदधाति सन्ते प्राणो वायुना गच्छतामित्याह वायुदेवत्यो वै वायावेवास्य प्राणञ्जहोति संयजत्रैरङ्गानि संयज्ञपति राशुषेत्याह यज्ञपतिमेवास्यासिशङ्गमयति विश्वरो वैष्ठोपरिष्टात्मशु ष्टात्पशुमभ्यमेतस्मादुपरिष्टात्पशुकुंसमनग्निमेध्यमेवैनङ्कलोत्यस्तयोर्णेदेशन्दाकुस्येवर्णेदेहत्तरुणेदेसप्तग्राम्याः पशवः सप्तारण्याः सप्तछन्दाकुस्य भयस्यावृद्ध्या एकादश प्रयाजानेदशवैकाप्राणात्मैकादशोयावानेव पशुस्तम् प्रयजति वपामेकः प्रेषय आत्मैवात्मानम् प्रेषय एव द्रो वै स्वधि दर्वज्रो योपशकलो घृतम् खल वै देवावज्रम् कृत्वा सोममग्नम् हृदे नाकोपशुन्द्रायेथामित्याह वज्रेणैवैनम् दशे कृत्वा लभते पर्यज्ञकरोति सर्वहृतमेवैनम् करात्यस्कन्धाया स्कन्दगुहितद्यद्भुतस्य स्कन्दरित्रिः पर्यज्ञकरोति त्रया वृत्तियज्ञोऽथ रक्षतामुपहत्यैर्ब्रह्मवादिनावरञ्जन्दारभ्यः पुषो नारभ्या इति मृत्युमेव एष नीयते यत्पशुस्तञ्जदन्मारभेदप्रमायुगोयमानस्यादथो खल्वाः सुवर्गाय वा एष लोकाय नीयते यत्पशुरिति यन्नान्मारभेद सुवर्गाल्लोकाद्यजमानो हीयेदमुपाश्रवणेभ्यामन्वारभते तन्नेवान्वारब्धन्नेवानन्वारब्धमुपप्रेषहोतरहव्या देवेभ्यैत्याहेषितगुह्यकर्म क्रियतेरेवतेर्यज्ञपदिम्प्रियथा विशदेत्याह यथा यजुरेवैतरज्ञिना पुरस्तादेतिरक्षसामुपहत्येव्या सम्प्रजः पाहीति परि स्कन्धायास्कन्दगंहितस्कन्धमेवैनम् करोति पराङ्गावर्तते धर्यः पशोस्तम् एव तन्निन्धत आत्मनो नापुरस्काय गच्छति श्रियम् प्रपशो नाप्नोति एवम् वेदपश्चाल्लोका वा एषा प्राच्युदानीयते यत्पत्नेनमस्तादानेत्याहादित्यस्य वै रश्मय आधानास्तेभ्य एव नमस्करोत्यनर्वाप्नेहीत्याह भ्रातृभ्यो वा पुनत्ये घृतस्य कुल्यामनसः प्रजया सह राजस्पोषेणेत्याहादिशमेवैतामाशास्त आपो देवी शुद्धाय वैत्याह यथा यजुरेवैतत् पुषार्वारथस्य प्राणान् शुगच्छति वाक् आप्यायताम् प्राणस्थ आप्यायतामित्याह प्राणेभ्य एवास्य शुचिगो समयसा प्राणेभ्योऽधिपृथिवीगो प्रविशति समहोऽभ्यामिति निनयत्यः रात्राभ्यामेव पृथिवी शुचिगो समयत्योषधेत्रायस्वैनग्रस्वशिमैनगुंशिगुंसैरित्याह वज्रो वै स्वधिशान्तिवार्षुराच्छति मध्यतोहि मनुष्या आच्छति जलस्येनमाच्छत्य लोकेन गुहि मनुष्या आच्छन् दिव्यावृत्ते रक्ष
रक्षसाम् भागोऽसीतिस्थभिमुतोपहिरक्त्वास्यस्मै रक्षागुंसि निरमदयत इदमहगो रक्षोधमन्तमानयामि योऽस्मान् वेष्टयञ्च वयम् दुष्मैत्याहद्धो वा पुरुषो यञ्जैवद्वेष्टयस्तेनम् वेष्टितामन्तमानयतिषेद्वेदि वपामुत्थिरतिच्छते वह्येष यो यजते इदमधृञ्जाद्रोऽस्यन्नोपधृञ्जादयिता स्यादन्ययोपधृणत्यन्यजानधृत्यैकृतेनत्या वा पृथिवी प्रामित्याहत्या वा पृथिवी एवसेनानत्यच्छिन्नारायस्वीर इत्याहयथायुर्येवैतत्क्रोरमिव वा एतत्क्रोधियत्तपामुख्यदत्यर्मन्तरिक्षमन्विहेत्या हशान्ति प्रवा एषोऽस्मान्लोकाश्चिव धेयः पशुम् मृत्युवे नीयमानमन्वारभदेव पाश्रवणे पुनरन्वारभतेऽस्मिन्नेव लोके प्रतिष्ठत्यग्निना पुरस्तादेति रक्षसामुपहत्या देवता एव हव्येनान्वेदिनान्तमङ्गारमतिहरे देवता अधिमन्येत वा योगैः स्तोकानामित्याहतस्माद्विभक्तास्तोका अवपद्यन्ते क्रङ्गा एतत्पशूना यद्वपाक्रमोषधीनां परिहरग्रे नैवाक्रमो समर्थयत्यथो ओषधीष्वेव पशून् प्रतिष्ठापयति स्वाहा कृतेभ्यः प्रेष्येत्याह यज्ञस्य समिष्टि प्राणापानो वा एतौ पशूनान्यप्रसदात्यमात्मापृषदात्यमभिकार्यमपामभिकारयत्यात्मन्येव पशूनां प्राणापानो दधाति स्वाहोत्थमसन्मार्दङ्गच्छति स्मवीमारुतो देवानाम् श्रवणे प्रहरति ते नैवेने प्रहरति विशोचे प्रहरतिष्वञ्जो प्राणापानौ पशुमालभ्य प्रोढासन्निर्वपति समेधमेवैनमालभते उपया प्रचर्य प्रोढाशेन प्रचलत्योर्वै प्रोढाशकोर्जमेव पशूनाम् मध्यतो दधात्यथो पशोरेव छत्रमपि दधाति पृषदाज्यस्योपहत्यत्रिप्रच्छति देवायोषतगोहसेन सा प्राणापानो वा हेतो पशूनाम् निपृषदात्यम् पशो खलु वा आलब्धश्च हृदयमात्माभिसमेधयत्पृषदात्येन हृदयमधिकारयत्यात्मन्नेव पशूनाम् प्राणापानो दधाति पशुना वै देवास्वर्गल्लोकमायन्ते मन्यन्त मनुष्यानां वा भविष्यन्ति तस्य शिरश्छत्वा मेधं प्राक्षारयन् स प्रक्षोभवत्तत्प्रक्षस्य प्रक्षत्मै यत्प्रक्षसाकोत्तरबर्हिर्भवति सुमेधस्यैव पशोरवद्यपशं वैह्यमाणगो रक्षागस्य न सुतन्तेऽन्तरायो पञ्चाहवनीयन्तहृदक्षसामुपहत्ये पशोर्वा आलब्धस्य मनोपक्रामति मनोदाये विशोपदीयमानस्यानुब्रूहेत्याहमनेवास्यावरुन्ध एकादशावधानान्यवद्यति दश वै पशोः प्राणा आत्मैकादशायावानेव पशुस्तस्यावद्यति हृदयस्याग्रेवद्यथिह्वायाक्षसो हृदयेनाभिगच्छति तद्यप्पया वदति धनद्वदत्येनद्वै पशोर्यथा पूर्वं यस्यैवमवदाय यथा कामोत्तरेषामवद्यति यथा पूर्वमेवास्य पशोरवत्तं भवति मध्यतो गतस्यावद्यति मध्यतो हि प्राणोत्तमस्यावद्यच्युत्तमो हि प्राणो यदेतरं यदेतरमभयमेवाजामि जायमानो वै ब्राह्मणस्थिरभिरणमायायते ब्रह्मचर्येण ब्रह्मचारि भासि तदवदानैरेवावदयते तदवदाना मामवदानत्वम् देवासुरासंयत्ता आसन्ते देवा अग्निमब्रुवन्त्वया वीरेणासुरानभिकवामेति सोऽब्रवेत्तरम् नृणे पशोरुद्धारमुद्धरा इति स एतमुद्धारमदहरधनोर्वार्थस्य कृतम् मध्यदश्रवणञ्जघनार्थस्य ततो देवा अभवन्परासुरायत्रयङ्गाणागो समभद्यति भ्रातृया भवत्यात्मना परास्य भ्रातृया भवत्यक्ष्णया विद्यते तस्मादक्ष्णया पशुवाङ्गानि प्रहरन्ति प्रतिष्ठित्यै मेधसहस्रचोक्तोर्णोति मेधो रूपा वै पशो रूपमेव पशुशुधादियोषन्नवधाय प्रोर्णोतिरसो वा एष पशूनाङ्गद्योरसमेव पशुशुधादिपार्श्वेन वसा होमं प्रयोति मध्यं वा एतत्पशूनाङ्गत्पार्श्वगुणस एष पशूनाङ्गद्वसा यत्पार्श्वेन वसा होमं प्रयोति मध्यत एव पशूनागुणसं दधा जघ्नन्ति वा एतत्पशुञ्जत्सम् ैन्द्रः खलु वै देवतया प्राण ऐन्द्रोपान ऐन्द्रः प्राणो अङ्गे अङ्गे प्राणापानावेव पशुषुधाति देवत्वष्टर्भोरिते सगोसमेत्यत्याहत्वाष्टा हि देवतया पशुभो विषुरूपायत्सलक्ष्माणो भवतेत्याहविषुरूपाह्येते सन्धत्सलक्ष्माण एतर्हि भवन्ति देवत्रायन्तमोशेषखायो नुत्वा मातापितरो मदन्तित्याहानमतमेवैनम् मात्रा पित्रा सुवर्गम् लोकङ्गमयत्यर्थत्येव सा होमञ्जुहोत्यसौ वा अर्थत्य इमर्थत्य इमे एव रसेनानक्तिरिशो दिशो दृश एव रसेनानक्तिः एव
ृन्धे प्राणापानौ वा एतो पशूनाङ्गिपृषदात्यम् वानस्पत्या खलु वै देवतया पशुपायत्पृषदात्यस्य महत्या हवनस्पदयेन प्रोहिवनस्पदये प्रेष्यति प्राणापानावेव पशुषु दधात्यन्यस्यान्यस्य समवत्तको समवत्यति तस्मान्नानारूपाः पशवो योष्णोपसिञ्जितरसो वा एष पशूनाङ्गिद्यो रसमेव पशुषु दधातीडामुपः पेने पशवो वा इडा पशूनेवोपह्वयते चतुर्वह्वयते चतुष्पादो हि पशवोऽयम् कामयेदादित्यमेतस्कन्दस्मादध्यान्मेदो रूपा वै पशवो रूपेणैवैनम् पशुभ्यो निर्भजत्य पशुरेव भवतीयम् कामयेद पशुमान् स्यादिमेतस्वत्तस्मादध्यान्मेदो रूपा वै पशवो रूपेणैवास्मै पशूनवरन्धे पशुमानेव भवति प्रजापतिर्यज्ञमसृजतसहाज्यम् पुरस्तादसृजत पशुम् मध्यतः पृषदाद्यम् पश्चात्तस्मादात्येन प्रयाजायित्यन्ते पशुना मध्यतः पृषदाद्येनानु याजास्तस्मादेतम् मिश्रमिव पश्चात् एकादशानुयाजादश वै पशवः प्राणा आत्मैकादशो यावानेव पशुस्तमनु यजदिघ्नन्ति वा एतत्पशुन्यत्सम् निपयन्ति प्राणाभानो खलु वा एतो पशूनाङ्गिपृषदात्येनानुयाजानु प्राणापानावेव पशुषु दधाति इति षष्ठकाण्डे तृतीयः प्रश्नः समाप्तः।